नमो नमः। मम नाम अभय अस्मि। अहं भोजपुरी भाषा विषये विकासः क्षेत्र विकासक्रमम् इत्यादि विषये च वदामि। भोजपुरी भाषा प्राचीनस्य महाराष्ट्री सौरसेनी प्राकृतस्य अर्धमागधी अभ्रंशरूपेण विकासम् अभवत्। एषा भाषा पूर्वभारते भोजपुरप्रदेशे विशेषतः प्रस्फुटिता। भोजपुरी भाषायाः क्षेत्रं भोजपुरप्रदेशे आर्यभाषावर्गे अन्तर्भूता अभ्रंशोत्पन्ना। एषा भाषा पूर्वभारते विशेषतः उत्तरप्रदेशस्य पूर्वाङ्गे, बिहारस्य पश्चिमभागे, नेपालदेशस्य दक्षिणप्रदेशे च विस्तृता अस्ति। भोजपुरी भाषायां बहवः जनाः शोधं कृतवान्। किञ्चित् जनस्य अहं नाम वदामि। प्रथमं जान् अब्राहम ग्रियर्सन स्वकीयपुस्तके लिङ्ग्विस्टिक् सर्वे ऑफ इंडिया। द्वितीयम् अस्ति सुनीति कुमार चटर्जी स्वकीयपुस्तके ओरिजिन एंड डेवलपमेंट ऑफ द भोजपुरी लैंग्वेज। अस्मिन्नेव ग्रन्थे महाराष्ट्रीय सौरसेनी प्राकृतानां भोजपुरी विकासे प्रमुखं योगदानं स्पष्टं निरूपितम्। भोजपुरी भाषायाः क्रमिक विकासः। भोजपुरी भाषायाः विकासः भारतीय आर्यभाषाणां समान विकासक्रमम् अनुसरति। अस्याः भाषायाः इतिहासः मुख्यतया त्रिषु अवस्थासु विभज्यते: प्राकृत अवस्था, अभ्रंश अवस्था, नव्य भारतीय अवस्था इति। प्राकृत अवस्था प्रथमः। अस्य कालक्रमः 600 ईसा पूर्वतः 600 ईसा पर्यन्तम् अस्ति। अस्य कालक्रमस्य मूलरूपं मगधी प्राकृतम् आसीत्। तस्यां भाषायां शब्दरूपाणि सरलानि, ध्वनयः कोमलानि, व्याकरणबद्धनानि न्यूनानि च आसन्। एवमेव पूर्वभारतीय भाषाणाम् अवधी, मगही, भोजपुरी आदिषु आधाररूपेण प्राकृत भाषा प्रतिष्ठिता। द्वितीयम् अभ्रंश अवस्था। अभ्रंश अवस्थायाः कालक्रमः 600 ईसातः 1200 ईसा पर्यन्तम्। अस्यां भाषायां मागधी अभ्रंशः निष्पन्नः। अस्मिन् अवस्थायां भोजपुरी भाषायाः स्वीय विशेषता सर्वनामरूपाणि, क्रियापदरूपाणि, वाक्यविन्यासः च, ध्वनिषु संक्षेपः, नासिकीकरणं, लोकप्रचलिता उच्चारणशैली च दृश्यते। तृतीयम् अवस्था नव्य भारतीय अवस्था। अस्मिन् अवस्थायां कालक्रमः 1200 ईसातः 1600 ईसा पर्यन्तम्। अस्मिन् काले भोजपुरी भाषा स्वतंत्र भाषारूपेण विकसितवती। अस्यां भाषायां लोककथा, लोकगीतं, लोकनाटकं, लोकोक्तयः च अस्याम् उपयुज्यमानानि। भोजपुरी भाषायाः साहित्यं विस्तृतम् अस्ति। प्रथमं भोजपुरी भाषायाः लोकगीतं विशेषतया पृथक् पृथक् समयस्य त्यौहारस्य उपरि भिन्न भिन्न प्रकारेण गीतं गायन्ति, यथा कजरी गीत, सोहर, बिरहा, फाग, जोगिरा इत्यादि बहवः गीतानि सन्ति। विशेषतया अहं कजरी गीतस्य विशेषतां दास्यामि। यथा कजरी गीतस्य पद्येषु श्रावणमासस्य मेघा हरितशोभा तथा प्रेयसी प्रेमस्य भावः मनोहरतया चित्रिता। अस्मिन् गीते नायिकायाः विरहवेदनानां प्रियतम न आगमनस्य आकाङ्क्षया च सूक्ष्मतया वर्ण्यते। द्वितीयम् अस्ति लौकिककथा। लौकिककथा भोजपुरी लोककथायाः वीरत्वस्य, प्रेमबुद्धेः, त्यागस्य, दानस्य, न्यायस्य च जीवनं चित्र प्रदर्शयन्ति। एषा कथा ग्रामजीवनस्य सांस्कृतिक
परम्परां च उज्ज्वलयन्ति। अद्यापि एषा कथा लोकगीतैः लोकनाट्यज्ञाः नाटकैः च जीविता भवन्ति। तृतीयम् अस्ति लोकोक्तयः। लोकोक्तयः त्रिषु प्रकारेषु अस्ति। प्रथमम् अस्ति जीवनानुभवधारितः। भोजपुरी लोकोक्तयः दैनिक जीवनस्य अनुभवेषु, कृषिकर्मणि, गृहकार्येषु, सामाजिक स्थितिषु अधिष्ठिता भवन्ति। उदाहरणतया यत्र इच्छा तत्र मार्गः। भोजपुरी भाषायां यदि कथयामः जहाँ चाह वहाँ रह। द्वितीयम् अस्ति व्यङ्ग्ययुक्ता हास्यपूर्णा च। एताः लोकोक्तयः हास्येन सह सत्यं प्रकाशयन्ति। यथा रिक्तपात्रस्य शब्दो महान्। भोजपुरी भाषायां थाली थाली बड़ा बतंगड़ इत्यादि कथ्यते। तृतीयम् अस्ति लघुवाक्येषु गम्भीरसन्देशः, अर्थात् अल्पवाक्ये महदर्थः सूचितः भवन्ति। यथा परिश्रमं विना फलं न लभ्यन्ते, यथा कर्मं तथा फलं, जैसं कर्म वशं पैवम्। भोजपुरी भाषायां कथयन्ते। चतुर्थम् अस्ति लोकनाटकम्। भोजपुरी भाषा लोकनाटकेषु विशेषरूपेण समृद्धा दृश्यते। अस्याः नाटकपरम्परायाः मुख्यं योगदानं भिखारी ठाकुर इत्यस्य अस्ति। अस्य नाटकानि विदेशीया गवर्गीयोर् बेटी बेचवा सामाजिकस्थितीनां मार्मिकचित्रणं कुर्वन्ति। भोजपुरी लोकनाटकेषु नौटंकी, लोरिका च प्रमुखा परम्परा स्तः, यत्र गीतः, नृत्यं, हास्य, व्यङ्ग्यं च सम्यक् समन्वितम् एतेषु समृद्धा भवन्ति। भोजपुरी भाषायां वैज्ञानिक समीक्षणम्। भोजपुरी भाषा पूर्वभारतीय आर्य भाषा समूहस्य एका प्रमुखा भाषा अस्ति। अस्याः भाषायाः ध्वनिव्यवस्था, रूपरचना, वाक्यविन्यासः च वैज्ञानिकदृष्ट्या अत्यन्तं विशिष्टं दृश्यते। ध्वनिशास्त्रे अस्याः स्वराः स्पष्टा, व्यञ्जनानि प्रबलान्यानि, दीर्घस्वरः, ह्रस्वस्वरभेदः सूक्ष्मतया गम्यते। रूपशास्त्रे नामपदानां, क्रियापदानां च रूपप्रक्रियाणां सरलव्यवस्थिता भवन्ति। अहं संस्कृतभाषा सह भोजपुरी भाषायाः तुलनात्मकवर्णनं करोमि। भोजपुरी भाषा संस्कृतभाषायाः प्राचीनपरम्परायाः नव्यविकासः इति मन्यते। संस्कृतं भारतस्य आद्यप्राचीना आर्यभाषा। अत्र व्याकरणरचना, विभक्तयः, धातुरूपाणि च अत्यन्तं विशालानि सन्ति। भोजपुरीति तु लोकप्रचलिता भाषा, यस्यां ध्वन्याः अधिकरणं सरलं, रूपपरिवर्तनं लघु तथा प्रयोगः व्यवहारप्रधानः दृश्यते। उभयोरपि भाषयोः शब्दभण्डारे महान् साम्यं दृश्यते। यथा पितृ पिता, दुग्धं दुग्ध, मस्तक मथा इत्यादयः। संस्कृते ज्ञ त्र ष्ठ इत्यादि ध्वनयः भोजपुरी भाषायां ज ज्ञ त्र शब्दस्य तीर ष्ठ शब्दस्य ठ इति सरलरूपेण परिवर्तिता भवन्ति। संस्कृतः शास्त्रीय धार्मिक च भाषा रूपं धारयति। भोजपुरी भाषा तु लोकगीतः, कथानकं प्रचलितव्यवहारेषु विशेषतया विकसितवती। अस्तु, धन्यवादः।